श्रीगणेशाय नमः। अथ श्री पद्मपुराणोक्त निरोगकारी आदित्यहृदय स्तोत्रम्। आदित्यः प्रथमं नाम, द्वितीयं तु दिवाकरः, तृतीयं भास्करः प्रोक्तं, चतुर्थं च प्रभाकरः, पंचमं च सहस्रांशु, षष्ठं चैव त्रिलोचनः, सप्तमं हरिदस्वं च, अष्टमं तु अहर्पतिः, नवमं दिनकरः प्रोक्तं, दशमं द्वादशात्मकः, एकादशं त्रिमूर्तिश्च, द्वादशं सूर्य एव तु, द्वादशादित्यनामानि प्रातः काले पठेन्नरः, दुःस्वप्नो नश्यति तस्य, सर्वदुःखं च नश्यति, दद्रुकुष्ठहरं चैव, दारिद्र्यं हरति ध्रुवम्, सर्वतीर्थकरं चैव, सर्वकामफलप्रदम्। यः पठेत् प्रातरुत्थाय, भक्त्या स्तोत्रमिदं नरः, सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च। सूर्यद्वादशनाम नमस्कारम्। ॐ आदित्याय नमः, ॐ दिवाकराय नमः, ॐ भास्कराय नमः, ॐ प्रभाकराय नमः, ॐ सहस्रांशवे नमः, ॐ त्रिलोचनाय नमः, ॐ हरिदस्वाय नमः, ॐ विभावसवे नमः, ॐ दिनकराय नमः, ॐ द्वादशात्मकाय नमः, ॐ त्रिमूर्तये नमः, ॐ सूर्याय नमः। विनियोगः। ॐ अस्य श्री आदित्यहृदय स्तोत्रमन्त्रस्य श्रीकृष्ण ऋषिः अनुष्टोप्छन्दः श्रीसूर्यनारायणो देवता हरितहयरथं दिवाकरं घृणिरिति बीजं नमो भगवते जितवैश्वानर जातवेदसे नमः इति शक्तिः अंशुमानिति कीलकम् अग्निकर्म इति मन्त्रः मम सर्वरोगनिवारणाय श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः। स्तवः। अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत् पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं बाह्वोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्ता उष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसेत् पृष्ठे त्वघर्मणं विद्यात् आदित्यं नाभिमण्डले कट्यां तु विन्यसेद्धंसं रुद्रमूर्वो विन्यसेत् जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत् बाह्यतस्तु तमोघ्नं सं भगमभ्यन्तरे न्यसेत् एष आदित्यविन्यासो देवानामपि दुर्लभः न्यासं मूर्ध्नि अर्काय नमः ललाटे रवये नमः करयोः सूर्याय नमः कर्णयोः दिवाकराय नमः नासिकायां भानवे नमः मुखे भास्कराय नमः ओष्ठयोः पर्जन्याय नमः जिह्वायां तीक्ष्णाय नमः कण्ठे सुवर्णरेतसे नमः स्कन्धयोः तिग्मतेजसे नमः बाह्वोः पूषणाय नमः पृष्ठे मित्राय नमः
दक्षहस्ते वरुणाय नमः वामहस्ते त्वष्टारं नमः हस्तौ उष्णकराय नमः हृदये भानुमते नमः स्तनयोः महातेजसे नमः उदरे आदित्याय नमः पृष्ठे अर्घमणाय नमः नाभौ विद्यादादित्याय नमः कट्यां हंसाय नमः ऊर्वोः रुद्राय नमः जाह्नोः गोपतये नमः जङ्घयोः सवित्रे नमः पादयोः विवस्वते नमः गुल्फयोः प्रभाकराय नमः सर्वाङ्गे सहस्रांशवे नमः दिग्विदिक्षु भगाय नमः बाह्ये तमोघ्नंसाय नमः अभ्यन्तरे भगाय नमः ध्यानम् भास्वदरत्नाढ्यमौलिः स्फुरदधररुचा रञ्जितश्चारुकेशो भास्वान् यो दिव्यतेजः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहग्रहणसहितो भाति यश्चोदयाद्रौ सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः अर्घ्यम् एहि सूर्यसहस्रांशो तेजो राशिः जगत्पते अनुकम्पय मां भक्त्या गृहाणार्घ्यं दिवाकर मन्त्रम् ॐ घृणिः सूर्य आदित्य सूर्यस्तुतिः अग्निमीले नमस्तुभ्यम् ईशतूर्यस्वरूपिणे अग्न्यायाहि वीतये त्वं नमस्ते ज्योतिषाम्पते शन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तु ते धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीप नमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथ संयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपम् अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। जय जय श्री पद्मपुराणे श्री कृष्णार्जुन संवादे आदित्य हृदय स्तोत्र। अथ श्री सर्वरोगनाशक श्री सूर्य स्तवराज स्तोत्र। विनियोगः ओम श्री सूर्य स्तवराज स्तोत्रस्य श्री वशिष्ठ ऋषिः अनुष्टुप् छन्दः श्री सूर्यो देवता सर्वपाप क्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ऋष्यादिन्यासः श्री वशिष्ठ ऋषये नमः। शिरसि अनुष्टुप् छन्दसे नमः। मुखे श्री सूर्यदेवाय नमः। हृदि सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगाय नमः। अंजलौ ध्यानम् ओम रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं पद्मादिभिः अलङ्कृतं मानसपूजनम् एवं स्तोत्रपाठः। ओम विकरतनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च
सर्वदेव नमस्कृतः एकविंशतिः इत्येष स्तव इष्टः सदा मम फलश्रुतिः श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः यः एतेन महाबाहो द्वे सन्धे स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद् रोगाद् विमुक्तवान् भगवान् सूर्यनामावली विकर्तन विवस्वान मार्तण्ड भास्कर रविः लोकप्रकाशकः श्रीमान् लोकचक्षु ग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपन तापन शुचि सप्ताश्ववाहन गभस्तिहस्तब्रध्न सर्वदेव नमस्कृत श्री सूर्यनारायणार्पणमस्तु। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं च प्रभाकरः पंचमं च सहस्रांशु षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वं च अष्टमं तु अहर्पतिः नवमं दिनकरः प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिश्च द्वादशं सूर्य एव तु द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःस्वप्नो नश्यति तस्य सर्वदुःखं च नश्यति दद्रुकुष्ठहरं चैव दारिद्र्यं हरति ध्रुवम् सर्वतीर्थकरं चैव सर्वकामफलप्रदम् यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च सूर्यद्वादशनाम नमस्कारम् ॐ आदित्याय नमः ॐ दिवाकराय नमः ॐ भास्कराय नमः ॐ प्रभाकराय नमः ॐ सहस्रांशवे नमः ॐ त्रिलोचनाय नमः ॐ हरिदस्वाय नमः ॐ विभावसवे नमः ॐ दिनकराय नमः ॐ द्वादशात्मकाय नमः ॐ त्रिमूर्तये नमः ॐ सूर्याय नमः विनियोगः ॐ अस्य श्री आदित्यहृदय स्तोत्रमन्त्रस्य श्रीकृष्ण ऋषिः अनुष्टोप्छन्दः श्री सूर्यनारायणो देवता हरितहयरथं दिवाकरं घृणिरिति बीजं नमो भगवते जितवैश्वानर जातवेदसे नमः इति शक्तिः अंशुमानिति कीलकम् अग्निकर्म इति मन्त्रः मम सर्वरोगनिवारणाय श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः स्तवः अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत् पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कण्ठे
स्कन्धयोस्तिग्मतेजसाम् बाह्वोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्ता उष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसेत् पृष्ठे त्वघर्मणं विद्यात् आदित्यं नाभिमण्डले कट्यां तु विन्यसेद्धंसं रुद्रमूर्वो विन्यसेत् जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत् बाह्यतस्तु तमोघ्नं सं भगमभ्यन्तरे न्यसेत् एष आदित्यविन्यासो देवानामपि दुर्लभः न्यासं मूर्ध्नि अर्काय नमः ललाटे रवये नमः करयोः सूर्याय नमः कर्णयोः दिवाकराय नमः नासिकायां भानवे नमः मुखे भास्कराय नमः ओष्ठयोः पर्जन्याय नमः जिह्वायां तीक्ष्णाय नमः कण्ठे सुवर्णरेतसे नमः स्कन्धयोः तिग्मतेजसे नमः बाह्वोः पूषणाय नमः पृष्ठे मित्राय नमः दक्षहस्ते वरुणाय नमः वामहस्ते त्वष्टारं नमः हस्तौ उष्णकराय नमः हृदये भानुमते नमः स्तनयोः महातेजसे नमः उदरे आदित्याय नमः पृष्ठे अर्घमणाय नमः नाभौ विद्यादादित्याय नमः कट्यां हंसाय नमः ऊर्वोः रुद्राय नमः जाह्नोः गोपतये नमः जङ्घयोः सवित्रे नमः पादयोः विवस्वते नमः गुल्फयोः प्रभाकराय नमः सर्वाङ्गे सहस्रांशवे नमः दिग्विदिक्षु भगाय नमः बाह्ये तमोघ्नंसाय नमः अभ्यन्तरे भगाय नमः ध्यानं भास्वद्रत्नाढ्यमौलिः स्फुरदधररुचा रञ्जितश्चारुकेशो भास्वान् यो दिव्यतेजः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहग्रहणसहितो भाति यश्चोदयाद्रौ सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः अर्घ्यम् एहि सूर्यसहस्रांशो तेजो राशिः जगत्पते अनुकम्पय मां भक्त्या गृहाणार्घ्यं दिवाकर मन्त्रम् ॐ घृणिः सूर्य आदित्य सूर्यस्तुतिः अग्निमीले नमस्तुभ्यम् ईशतूर्यस्वरूपिणे अग्न्यायाहि वीतये त्वं नमस्ते ज्योतिषाम्पते सन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तु ते धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीप नमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथ संयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपम् अन्यथा शरणं नास्ति त्वमेव शरणं मम
तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। जय जय श्री पद्मपुराणे श्री कृष्णार्जुन संवादे आदित्य हृदय स्तोत्र। अथ श्री सर्वरोगनाशक श्री सूर्य स्तवराज स्तोत्र। विनियोगः। ओम श्री सूर्य स्तवराज स्तोत्रस्य श्री वसिष्ठ ऋषिः अनुष्टुप् छन्दः। श्री सूर्यो देवता सर्वपाप क्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ऋष्यादिन्यासः। श्री वसिष्ठ ऋषये नमः। शिरसि अनुष्टुप् छन्दसे नमः। मुखे श्री सूर्यदेवाय नमः। हृदि सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगाय नमः। अंजलौ ध्यानम्। ओम रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं पद्मादिभिः अलङ्कृतं मानसपूजनम् एवं स्तोत्रपाठः। ओम विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो बध्नश्च सर्वदेव नमस्कृतः एकविंशतिः इत्येष स्तव इष्टः सदा मम फलश्रुतिः श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः यः एतेन महाबाहो द्वे सन्धे स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद् रोगाद् विमुक्तवान् भगवान् सूर्यनामावली विकर्तन विवस्वान् मार्तण्ड भास्कर रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपन तापन शुचि सप्ताश्ववाहन गभस्तिहस्तब्रध्न सर्वदेव नमस्कृत श्री सूर्यनारायणार्पणमस्तु। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं च प्रभाकरः पंचमं च सहस्रांशु षष्ठं चैव त्रिलोचनः सप्तमं हरितस्वं च अष्टमं तु अहर्पतिः नवमं दिनकरः प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिश्च द्वादशं सूर्य एव तु द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःस्वप्नो नश्यति तस्य सर्वदुःखं च नश्यति दद्रुकुष्ठहरं चैव दारिद्र्यं हरति ध्रुवं सर्वतीर्थकरं चैव सर्वकामफलप्रदं यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च सूर्यद्वादश नाम नमस्कारम्
ॐ आदित्याय नमः। ॐ दिवाकराय नमः। ॐ भास्कराय नमः। ॐ प्रभाकराय नमः। ॐ सहस्रांशवे नमः। ॐ त्रिलोचनाय नमः। ॐ हरिदस्वाय नमः। ॐ विभावसवे नमः। ॐ दिनकराय नमः। ॐ द्वादशात्मकाय नमः। ॐ त्रिमूर्तये नमः। ॐ सूर्याय नमः। विनियोगः। ॐ अस्य श्री आदित्यहृदय स्तोत्रमन्त्रस्य श्रीकृष्ण ऋषिः अनुष्टोप्छन्दः श्रीसूर्यनारायणो देवता हरितहयरथं दिवाकरं घृणिरिति बीजं नमो भगवते जितवैश्वानर जातवेदसे नमः इति शक्तिः अंशुमानिति कीलकम् अग्निकर्म इति मन्त्रः मम सर्वरोगनिवारणाय श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः। स्तवः। अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत् पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं बाह्वोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्ता उष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसेत् पृष्ठे त्वघर्मणं विद्यात् आदित्यं नाभिमण्डले कट्यां तु विन्यसेत् धंसं रुद्रमूर्वो विन्यसेत् जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत् बाह्यतस्तु तमोघ्नं सं भगमभ्यन्तरे न्यसेत् एष आदित्यविन्यासो देवानामपि दुर्लभः। न्यासं मूर्ध्नि अर्काय नमः। ललाटे रवये नमः। करयोः सूर्याय नमः। कर्णयोः दिवाकराय नमः। नासिकायां भानवे नमः। मुखे भास्कराय नमः। ओष्ठयोः पर्जन्याय नमः। जिह्वायां तीक्ष्णाय नमः। कण्ठे सुवर्णरेतसे नमः। स्कन्धयोः तिग्मतेजसे नमः। बाह्वोः पूषणाय नमः। पृष्ठे मित्राय नमः। दक्षहस्ते वरुणाय नमः। वामहस्ते त्वष्टारं नमः। हस्तौ उष्णकराय नमः। हृदये भानुमते नमः। स्तनयोः महातेजसे नमः। उदरे आदित्याय नमः। पृष्ठे अर्घमणाय नमः। नाभौ विद्यादादित्याय नमः। कट्यां हंसाय नमः। ऊर्वोः रुद्राय नमः। जाह्नोः गोपतये नमः। जङ्घयोः सवित्रे नमः। पादयोः विवस्वते नमः। गुल्फयोः प्रभाकराय नमः। सर्वाङ्गे सहस्रांशवे नमः। दिग्विदिक्षु भगाय नमः। बाह्ये तमोघ्नंसाय नमः। अभ्यन्तरे भगाय नमः। ध्यानं भास्वदरत्नाढ्यमौलिः स्फुरदधररुचा रञ्जितश्चारुकेशो भास्वान् यो दिव्यतेजः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहग्रहणसहितो भाति यश्चोदयाद्रौ
सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः। अर्घ्यम् एहि सूर्यसहस्रांशो तेजो राशिः जगत्पते अनुकम्पय मां भक्त्या गृहाणार्घ्यं दिवाकर। मन्त्रम् ॐ घृणिः सूर्य आदित्य सूर्यस्तुतिः अग्निमीले नमस्तुभ्यम् ईशतूर्यस्वरूपिणे अग्न्यायाहि वीतये त्वं नमस्ते ज्योतिषाम्पते सन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तु ते धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीप नमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथ संयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपम् अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। जय जय श्री पद्मपुराणे श्री कृष्णार्जुन संवादे आदित्य हृदय स्तोत्र। अथ श्री सर्वरोगनाशक श्री सूर्य स्तवराज स्तोत्र विनियोगः। ओम श्री सूर्य स्तवराज स्तोत्रस्य श्री वशिष्ठ ऋषिः अनुष्टुप् छन्दः श्री सूर्यो देवता सर्वपाप क्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ऋष्यादिन्यासः श्री वशिष्ठ ऋषये नमः शिरसि अनुष्टुप् छन्दसे नमः मुखे श्री सूर्यदेवाय नमः हृदि सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगाय नमः। अंजलौ ध्यानम् ओम रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं पद्मादिभिः अलङ्कृतं मानसपूजनम् एवं स्तोत्रपाठः। ओम विकर्तनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो बध्नश्च सर्वदेव नमस्कृतः एकविंशतिः इत्येष स्तव इष्टः सदा मम फलश्रुतिः श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः यः एतेन महाबाहो द्वे सन्धे स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः। एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद् रोगाद् विमुक्तवान् भगवान् सूर्यनामावली
विकर्तन विवस्वानो मार्तण्ड भास्कर रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपन तापन शुचि सप्ताश्ववाहन गभस्तिहस्तब्रध्न सर्वदेव नमस्कृत श्री सूर्यनारायणार्पणमस्तु। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं च प्रभाकरः पंचमं च सहस्रांशु षष्ठं चैव त्रिलोचनः सप्तमं हरितस्वं च अष्टमं तु अहर्पतिः नवमं दिनकरः प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिश्च द्वादशं सूर्य एव तु द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःस्वप्नो नश्यति तस्य सर्वदुःखं च नश्यति दद्रुकुष्ठहरं चैव दारिद्र्यं हरति ध्रुवम् सर्वतीर्थकरं चैव सर्वकामफलप्रदम् यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च सूर्यद्वादश नाम नमस्कारम् ॐ आदित्याय नमः ॐ दिवाकराय नमः ॐ भास्कराय नमः ॐ प्रभाकराय नमः ॐ सहस्रांशवे नमः ॐ त्रिलोचनाय नमः ॐ हरिदस्वाय नमः ॐ विभावसवे नमः ॐ दिनकराय नमः ॐ द्वादशात्मकाय नमः ॐ त्रिमूर्तये नमः ॐ सूर्याय नमः विनियोगः ॐ अस्य श्री आदित्यहृदय स्तोत्रमन्त्रस्य श्रीकृष्ण ऋषिः अनुष्टोप्छन्दः श्री सूर्यनारायणो देवता हरितहयरथं दिवाकरं घृणिरिति बीजं नमो भगवते जितवैश्वानर जातवेदसे नमः इति शक्तिः अंशुमानिति कीलकम् अग्निकर्म इति मन्त्रः मम सर्वरोगनिवारणाय श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः स्तवः अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं कर्णयोश्च दिवाकरं नासिकायां न्यसेत् भानुं मुखे वै भास्करं न्यसेत् पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसं बाह्वोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्ता उष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसेत् पृष्ठे त्वघर्मणं विद्यात् आदित्यं नाभिमण्डले कट्यां तु विन्यसेत् धंसं रुद्रमूर्वो विन्यसेत् जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत् बाह्यतस्तु तमोघ्नं सं भगमभ्यन्तरे न्यसेत् एष आदित्यविन्यासो देवानामपि दुर्लभः न्यासं मूर्ध्नि अर्काय नमः ललाटे रवये नमः करयोः सूर्याय नमः कर्णयोः दिवाकराय नमः नासिकायां भानवे नमः मुखे भास्कराय नमः ओष्ठयोः पर्जन्याय नमः
जिह्वायां तीक्ष्णाय नमः कण्ठे सुवर्णरेतसे नमः स्कन्धयोः तिग्मतेजसे नमः बाह्वोः पूषणाय नमः पृष्ठे मित्राय नमः दक्षहस्ते वरुणाय नमः वामहस्ते त्वष्टारं नमः हस्तौ उष्णकराय नमः हृदये भानुमते नमः स्तनयोः महातेजसे नमः उदरे आदित्याय नमः पृष्ठे अर्घमणाय नमः नाभौ विद्यादादित्याय नमः कट्यां हंसाय नमः ऊर्वोः रुद्राय नमः जाह्नोः गोपतये नमः जङ्घयोः सवित्रे नमः पादयोः विवस्वते नमः गुल्फयोः प्रभाकराय नमः सर्वाङ्गे सहस्रांशवे नमः दिग्विदिक्षु भगाय नमः बाह्ये तमोघ्नंसाय नमः अभ्यन्तरे भगाय नमः ध्यानम् भास्वदरत्नाढ्यमौलिः स्फुरदधररुचा रञ्जितश्चारुकेशो भास्वान् यो दिव्यतेजः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहग्रहणसहितो भाति यश्चोदयाद्रौ सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः अर्घ्यम् एहि सूर्यसहस्रांशो तेजो राशिः जगत्पते अनुकम्पय मां भक्त्या गृहाणार्घ्यं दिवाकर मन्त्रम् ॐ घृणिः सूर्य आदित्य सूर्यस्तुतिः अग्निमीले नमस्तुभ्यम् ईशतूर्यस्वरूपिणे अग्न्यायाहि वीतये त्वं नमस्ते ज्योतिषाम्पते शन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तु ते धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीप नमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथ संयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरत्नं रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपम् अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। जय जय श्री पद्मपुराणे श्री कृष्णार्जुन संवादे आदित्य हृदय स्तोत्र। अथ श्री सर्वरोगनाशक श्री सूर्य स्तवराज स्तोत्र। विनियोगः ओम श्री सूर्य स्तवराज स्तोत्रस्य श्री वशिष्ठ ऋषिः अनुष्टुप् छन्दः श्री सूर्यो देवता सर्वपाप क्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ऋष्यादिन्यासः श्री वशिष्ठ ऋषये नमः। शिरसि अनुष्टुप् छन्दसे नमः। मुखे श्री सूर्यदेवाय नमः। हृदि सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगाय नमः। अंजलौ ध्यानम् ओम रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं पद्मादिभिः अलङ्कृतं मानसपूजनम् एवं स्तोत्रपाठः। ओम विकरतनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान्
लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः एकविंशतिः इत्येष स्तव इष्टः सदा मम फलश्रुतिः श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः यः एतेन महाबाहो द्वे सन्धे स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतम् एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः एवम् उक्त्वा तु भगवानः भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद् रोगाद् विमुक्तवान् भगवान् सूर्यनामावली विकर्तन विवस्वान मार्तण्ड भास्कर रविः लोकप्रकाशकः श्रीमान् लोकचक्षु ग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपन तापन शुचि सप्ताश्ववाहन गभस्तिहस्तब्रध्न सर्वदेव नमस्कृत श्री सूर्यनारायणार्पणमस्तु। आदित्यः प्रथमं नाम द्वितीयं तु दिवाकरः तृतीयं भास्करः प्रोक्तं चतुर्थं च प्रभाकरः पंचमं च सहस्रांशु षष्ठं चैव त्रिलोचनः सप्तमं हरिदस्वं च अष्टमं तु अहर्पतिः नवमं दिनकरः प्रोक्तं दशमं द्वादशात्मकः एकादशं त्रिमूर्तिश्च द्वादशं सूर्य एव तु द्वादशादित्यनामानि प्रातः काले पठेन्नरः दुःस्वप्नो नश्यति तस्य सर्वदुःखं च नश्यति दद्रुकुष्ठहरं चैव दारिद्र्यं हरति ध्रुवम् सर्वतीर्थकरं चैव सर्वकामफलप्रदम् यः पठेत् प्रातरुत्थाय भक्त्या स्तोत्रमिदं नरः सौख्यमायुस्तथारोग्यं लभते मोक्षमेव च सूर्यद्वादश नाम नमस्कारम् ॐ आदित्याय नमः ॐ दिवाकराय नमः ॐ भास्कराय नमः ॐ प्रभाकराय नमः ॐ सहस्रांशवे नमः ॐ त्रिलोचनाय नमः ॐ हरिदस्वाय नमः ॐ विभावसवे नमः ॐ दिनकराय नमः ॐ द्वादशात्मकाय नमः ॐ त्रिमूर्तये नमः ॐ सूर्याय नमः विनियोगः ॐ अस्य श्री आदित्यहृदय स्तोत्रमन्त्रस्य श्रीकृष्ण ऋषिः अनुष्टोप्छन्दः श्री सूर्यनारायणो देवता हरितहयरथं दिवाकरं घृणिरिति बीजं नमो भगवते जितवैश्वानर जातवेदसे नमः इति शक्तिः अंशुमानिति कीलकम् अग्निकर्म इति मन्त्रः मम सर्वरोगनिवारणाय श्रीसूर्यनारायणप्रीत्यर्थे जपे विनियोगः स्तवः अर्कं तु मूर्ध्नि विन्यस्य ललाटे तु रविं न्यसेत् विन्यसेत् करयोः सूर्यं
कर्णयोश्च दिवाकरं नासिकायां न्यसेद्भानुं मुखे वै भास्करं न्यसेत् पर्जन्यमोष्ठयोश्चैव तीक्ष्णं जिह्वान्तरे न्यसेत् सुवर्णरेतसं कण्ठे स्कन्धयोस्तिग्मतेजसां बाह्वोस्तु पूषणं चैव मित्रं वै पृष्ठतो न्यसेत् वरुणं दक्षिणे हस्ते त्वष्टारं वामतः करे हस्ता उष्णकरः पातु हृदयं पातु भानुमान् स्तनभारं महातेजा आदित्यमुदरे न्यसेत् पृष्ठे त्वघर्मणं विद्यात् आदित्यं नाभिमण्डले कट्यां तु विन्यसेद्धंसं रुद्रमूर्वो विन्यसेत् जाह्नोस्तु गोपतिं न्यस्य सवितारं तु जङ्घयोः पादयोस्तु विवस्वन्तं गुल्फयोश्च प्रभाकरं सर्वाङ्गेषु सहस्रांशु दिग्विदिक्षु भगं न्यसेत् बाह्यतस्तु तमोघ्नं सं भगमभ्यन्तरे न्यसेत् एष आदित्यविन्यासो देवानामपि दुर्लभः न्यासं मूर्ध्नि अर्काय नमः ललाटे रवये नमः करयोः सूर्याय नमः कर्णयोः दिवाकराय नमः नासिकायां भानवे नमः मुखे भास्कराय नमः ओष्ठयोः पर्जन्याय नमः जिह्वायां तीक्ष्णाय नमः कण्ठे सुवर्णरेतसे नमः स्कन्धयोः तिग्मतेजसे नमः बाह्वोः पूषणाय नमः पृष्ठे मित्राय नमः दक्षहस्ते वरुणाय नमः वामहस्ते त्वष्टारं नमः हस्तौ उष्णकराय नमः हृदये भानुमते नमः स्तनयोः महातेजसे नमः उदरे आदित्याय नमः पृष्ठे अर्घमणाय नमः नाभौ विद्यादादित्याय नमः कट्यां हंसाय नमः ऊर्वोः रुद्राय नमः जाह्नोः गोपतये नमः जङ्घयोः सवित्रे नमः पादयोः विवस्वते नमः गुल्फयोः प्रभाकराय नमः सर्वाङ्गे सहस्रांशवे नमः दिग्विदिक्षु भगाय नमः बाह्ये तमोघ्नंसाय नमः अभ्यन्तरे भगाय नमः ध्यानं भास्वदरत्नाढ्यमौलिः स्फुरदधररुचा रञ्जितश्चारुकेशो भास्वान् यो दिव्यतेजः करकमलयुतः स्वर्णवर्णः प्रभाभिः विश्वाकाशावकाशो ग्रहग्रहणसहितो भाति यश्चोदयाद्रौ सर्वानन्दप्रदाता हरिहरनमितः पातु मां विश्वचक्षुः अर्घ्यम् एहि सूर्यसहस्रांशो तेजो राशिः जगत्पते अनुकम्पय मां भक्त्या गृहाणार्घ्यं दिवाकर मन्त्रम् ॐ घृणिः सूर्य आदित्य सूर्यस्तुतिः अग्निमीले नमस्तुभ्यम् ईशतूर्यस्वरूपिणे अग्न्यायाहि वीतये त्वं नमस्ते ज्योतिषाम्पते सन्नो देवो नमस्तुभ्यं जगच्चक्षुर्नमोऽस्तु ते धवलाम्भोरुहणं डाकिनीं श्यामलप्रभां विश्वदीप नमस्तुभ्यं नमस्ते जगदात्मने पद्मासनः पद्मकरः पद्मगर्भसमद्युतिः सप्ताश्वरथ संयुक्तो द्विभुजो भास्करो रविः आदित्यस्य नमस्कारं ये कुर्वन्ति दिने दिने जन्मान्तरसहस्रेषु दारिद्र्यं नोपजायते नमो धर्मविपाकाय नमः सुकृतसाक्षिणे नमः प्रत्यक्षदेवाय भास्कराय नमो नमः उदयगिरिमुपेतं भास्करं पद्महस्तं सकलभुवनरत्नं
रत्नरत्नाभिधेयं तिमिरकरिमृगेन्द्रं बोधकं पद्मिनीनां सुरवरमभिवन्दे सुन्दरं विश्वरूपम् अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्षस्व परमेश्वर। जय जय श्री पद्मपुराणे श्री कृष्णार्जुन संवादे आदित्य हृदय स्तोत्र। अथ श्री सर्वरोगनाशक श्री सूर्य स्तवराज स्तोत्र। विनियोगः। ओम श्री सूर्य स्तवराज स्तोत्रस्य श्री वशिष्ठ ऋषिः अनुष्टुप् छन्दः श्री सूर्यो देवता सर्वपाप क्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगः। ऋष्यादिन्यासः श्री वशिष्ठ ऋषये नमः। शिरसि अनुष्टुप् छन्दसे नमः। मुखे श्री सूर्यदेवाय नमः। हृदि सर्वपापक्षयपूर्वक सर्वरोगोपशमनार्थे पाठे विनियोगाय नमः। अंजलौ ध्यानम्। ओम रथस्थं चिन्तयेद्भानुं द्विभुजं रक्तवाससे दाडिमी पुष्पसङ्काशं पद्मादिभिः अलङ्कृतं मानसपूजनम् एवं स्तोत्रपाठः। ओम विकरतनो विवस्वांश्च मार्तण्डो भास्करो रविः लोकप्रकाशकः श्रीमान् लोकचक्षुग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपनः तापनः चैव शुचिः सप्ताश्ववाहनः गभस्तिहस्तो ब्रध्नश्च सर्वदेव नमस्कृतः एकविंशतिः इत्येष स्तव इष्टः सदा मम फलश्रुतिः श्रीः आरोग्यकरः चैव धनवृद्धियशस्करः स्तवराज इति ख्यातः त्रिषु लोकेषु विश्रुतः यः एतेन महाबाहो द्वे सन्धे स्तिमितोदये स्तौति मां प्रणतो भूत्वा सर्वपापैः प्रमुच्यते कायिकं वाचिकं चैव मानसं यच्च दुष्कृतं एकजप्येन तत्सर्वं प्रणश्यति ममाग्रतः एकजप्यश्च होमश्च सन्ध्योपासनमेव च बलिमन्त्रोऽर्घ्यमन्त्रश्च धूपमन्त्रस्तथैव च अन्नप्रदाने स्नाने च प्रणिपाति प्रदक्षिणे पूजितोऽयं महामन्त्रः सर्वव्याधिहरः शुभः एवम् उक्त्वा तु भगवान् भास्करो जगदीश्वरः आमन्त्र्य कृष्णतनयं तत्रैवान्तरधीयत साम्बोऽपि स्तवराजेन स्तुत्वा सप्ताश्ववाहनः पूतात्मा नीरुजः श्रीमान् तस्माद् रोगाद् विमुक्तवान् भगवान् सूर्यनामावली विकर्तन विवस्वान् मार्तण्ड भास्कर रविः लोकप्रकाशकः श्रीमान् लोकचक्षु ग्रहेश्वरः लोकसाक्षी त्रिलोकेशः कर्ता हर्ता तमिस्रः तपन तापन शुचि सप्ताश्ववाहन गभस्तिहस्तब्रध्न सर्वदेव नमस्कृत। श्री सूर्यनारायणार्पणमस्तु।